ఓం శివాయ ఓం మహా ఓం జనాయ ఓం తపః ఓం సత్యం तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् ओमाभो ज्योतिरसोमृतं ब्रह्मभूर्भुवस्वः भगवत्कैङ्कर्यरूपं देवदेवस्य पार्वतीपरमेश्वरस्वामिनः देवतामुद्दिश्यार्थं चेतत्क्रियमाणेन सर्वशान्त्यर्थं वैवाहिकशान्तिकल्याणमहोत्सवकर्मणि यजमानस्य देवस्य देव्याः लोकरक्षणार्थं रक्षाधारणाक्षयकर्मणि रक्षाबन्धनपूजां च करिष्ये ॐ शुचिभ्यः ओम शन्नो शेषमावाहयामि नागराजमावाहयामि सहस्रशीर्षमावाहयामि रक्षाबंधन सूत्राः आचमनं समर्पयामि शेषाय नमः औपचारिकमन्त्रस्नानं समर्पयामि शेषाय नमः समर्पयामि नमस्करोमि नमः पार्वती అదే విధంగా